श्री स्वामी समर्थ। श्री स्वामी समर्थ अष्टोत्तरशत नामावली। महाराजांना दुग्धाभिषेक अथवा जलाभिषेक करताना म्हणावयाची नामावली। ॐ दिगंबराय नमः। ॐ वैराग्यांबराय नमः। ॐ ज्ञानांबराय नमः। ॐ स्वानंदबराय नमः। ॐ अतिदिव्यतेजांबराय नमः। ॐ काव्यशक्तिप्रदायिने नमः। ॐ अमृतमंत्रदायिने नमः। ॐ दिव्यज्ञानदत्ताय नमः। ॐ दिव्यचक्षुदायिने नमः। ॐ चित्ताकर्षणाय नमः। ॐ चित्तप्रशान्ताय नमः। ॐ दिव्यानुसंधानप्रदायिने नमः। ॐ सद्गुणविवर्धनाय नमः। ॐ अष्टोसिद्धिदायकाय नमः। ॐ भक्तिवैराग्यदत्ताय नमः। ॐ भुक्तिमुक्तिशक्तिप्रदायिने नमः। ॐ आत्मविज्ञानप्रेरकाय नमः। ॐ अमृतानन्ददत्ताय नमः। ॐ गर्वदहनाय नमः। ॐ षड्रिपुहरिताय नमः। ॐ भक्तसंरक्षकाय नमः। ॐ अनंतकोटिब्रह्माण्डप्रमुखाय नमः। ॐ चैतन्यतेजसे नमः। ॐ श्री समर्थयते नमः। ॐ अजानुबाहवे नमः। ॐ आदिगुरवे नमः। ॐ श्रीपाद श्रीवल्लभाय नमः। ॐ नरसिंहभानु सरस्वत्यै नमः। ॐ अवधूत दत्तात्रेयाय नमः। ॐ चंचलेश्वराय नमः। ॐ कुरौपुरवासिने नमः। ॐ गंधर्वपुरवासिने नमः। ॐ गिरनारवासिने नमः। ॐ श्रीशैत्यनिवासिने नमः। ॐ ओंकारवासिने नमः। ॐ आत्मसूर्याय नमः। ॐ प्रखरतेजप्रवर्तिने नमः। ॐ अमोघतेजानन्दाय नमः। ॐ दैदीप्यतेजोधराय नमः। ॐ परमसिद्धयोगेश्वराय नमः। ॐ कृष्णानन्द अतिप्रियाय नमः। ॐ योगिराजराजेश्वराय नमः। ॐ अकारणकारुण्यमूर्तये नमः। ॐ चिरञ्जीवचैतन्याय नमः। ॐ स्वानन्दकन्दस्वामिने नमः। ॐ स्मर्तुगामिने नमः। ॐ नित्यचिदानन्दाय नमः। ॐ भक्तचिन्तामणीश्वराय नमः। ॐ अचिन्त्यनिरञ्जनाय नमः। ॐ दयानिधे नमः। ॐ भक्तहृदयनरेशाय नमः। ॐ शरणागतकवचाय नमः। ॐ वेदस्फूर्तिदायिने नमः। ॐ महामन्त्रराजाय नमः। ॐ अनाहतनाथप्रदानाय नमः। ॐ सुकोमलपादाम्बुजाय नमः। ॐ चित्तशक्त्यात्मने नमः। ॐ अतिस्थिराय नमः। ॐ माध्याह्नभिक्षाप्रियाय नमः। ॐ प्रेमाभिक्षाङ्किताय नमः। ॐ योगक्षेमवाहिने नमः। ॐ भक्तकल्पवृक्षाय नमः। ॐ अनन्तशक्तिसूत्रधाराय नमः। ॐ परब्रह्माय नमः। ॐ अतितृप्तपरमतृप्त्याय नमः। ॐ स्वावलम्बनसूत्रदात्रे नमः। ॐ बाल्यभावप्रियाय नमः। ॐ भक्तिनिधानाय नमः। ॐ असमर्थसामर्थ्यदायिने नमः। ॐ योगसिद्धिदायकाय नमः। ॐ औदुम्बरप्रियाय नमः। ॐ वज्रसुकोमलतनुधारकाय नमः। ॐ त्रिमूर्तिध्वजधारकाय नमः। ॐ चिदाकाशव्याप्ताय नमः। ॐ केशचन्दनकस्तूरीसुगन्धप्रियाय नमः। ॐ साधकसञ्जीवन्यै नमः। ॐ कुण्डलिनीस्फूर्तिदात्रे नमः। ॐ अलक्ष्यरक्षकाय नमः। ॐ आनन्दवर्धनाय नमः। ॐ सुखनिदानाय नमः। ॐ उपमातीते नमः। ॐ भक्तिसङ्गीतप्रियाय नमः। ॐ अकारणसिद्धिकृपाकारकाय नमः। ॐ भवभयभञ्जनाय नमः। ॐ स्मितहास्यनन्दाय नमः। ॐ सङ्कल्पसिद्धाय नमः। ॐ सङ्कल्पसिद्धिदात्रे नमः। ॐ सर्वबन्धमोक्षदायकाय नमः। ॐ ज्ञानातीतज्ञानभास्कराय नमः। ॐ कीर्तिनाममन्त्राभ्यां नमः। ॐ अभयवरदायिने नमः। ॐ गुरुलीलामृतधाराय नमः। ॐ गुरुलीलामृतधारकाय नमः। ॐ वज्रसुकोमलहृदयधारिणे नमः। ॐ सविकल्पातीतनिर्विकल्पातीतसहजसमाधिभ्यां नमः। ॐ निर्विकल्पातीतसहजसमाधिभ्यां नमः। ॐ त्रिकालातीतत्रिकालज्ञानिने नमः। ॐ भावातीतभावसमाधिभ्यां नमः। ॐ ब्रह्मातीत अणुरेणुव्यापकाय नमः। ॐ त्रिगुणातीतसगुणसाकारसुलक्षणाय नमः। ॐ बन्धनातीतभक्तिकिरणबन्धाय नमः। ॐ देहातीतसदेहदर्शनदायकाय नमः। ॐ चिन्तनातीतप्रेमचिन्तनप्रकर्षणाय नमः। ॐ मौनातीत उन्मनीभावप्रियाय नमः। ॐ बुद्ध्यातीतसद्बुद्धिप्रेरकाय नमः। ॐ मत्प्रिय पितामह सद्गुरुभ्यां नमः। ॐ पवित्रमतात्यासाहेब चरणारविन्दाभ्यां नमः। ॐ अक्कलकोट स्वामी समर्थाय नमः।